सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ सप्तमोऽध्यायः। राजोवाच येन येनावतारेण भगवान् हरिरीश्वरः करोति कर्णरम्यानि मनोज्ञानि जनः प्रभो यच्छृण्वतोऽपैत्यरतिर्वितृष्णा सत्वं च शुद्ध्यत्यचिरेण पुंसः भक्तिर्हरो तत्पुरुषे च सख्यं तदेव हारं वद मन्यसे चेत् अतान्यदपि कृष्णस्य तोकाचरितमद्भुतं मानुषं लोकमासाद्य तज्जातिम् अनुरुन्धतः। श्रीशुक उवाच कदाचिदौतानिककौतुकाप्लवे जन्मर्क्षयोगे समवेतयोषितां वादित्रगीतद्विजमन्त्रवाचकैः चकारसूनोरभिषेचनं सती नन्दस्य पत्नी कृतमज्जनादिकं विप्रैः कृतस्वस्ययनं सुपूजितैः अन्नाद्यवासस्रगभीष्टेनुभिः सञ्जातनिद्राक्षमशेषयच्छनैः औतानिकौत्सुक्यमना मनस्विनी समागतान् पूजयति व्रजौकसः नैवाशृणोद्वैरुधितं सुतस्य सा रुदन् स्तनार्ति चरणौ दक्षिपते अदशयानस्य शिशोरनुल्पगप्रवाल मृद्भङ्गृहतं व्यवर्तत विद्वस्तनानारसकुप्यभाजनं व्यत्यस्तचक्राक्षविभिन्नकुभरं दृष्ट्वा यशोदा प्रमुखा व्रजस्त्रिय औतानिके कर्मणि याः समागताः नन्दादयश्चाद्भुतदर्शनाकुलाः कथं स्वयं वै शकटं विपर्यघाते ऊचोरव्यवसितमतीन् गोपान् गोपीश्च बालकाः रुदतानेन पादेन क्षिप्तं एतन्न संशयः न ते श्रद्धधिरे गोपा बालभाषितमित्युत अप्रमेयं बलं तस्य बालकस्य न ते विदुः रुदन्तं सुतमाधाय यशोदाग्रहशङ्किता कृतस्वस्ययनं विप्रैः सूक्तैस्तनमपाययत् पूर्ववत् स्थापितं गोपैः बलिभिः सपरिचितं विप्राहुत्मार्चयाञ्चक्रुः दध्यक्षतकुशाम्बुभिः ये असूयानृतमम्भेर्ष्यया हिंसा मानविवर्जिताः न तेषां सत्यशीलानाम् आशिषो विफलाः कृताः इति बालकमाधाय सामर्ग्यजुर्वुपाकृतैः जलैः पवित्रौषधिभिः अभिषिच्य द्विजोत्तमैः वाचयित्वा स्वस्ययनं नन्दगोपः समाहितः हुत्वा चाग्निं द्विजातिभ्यः प्राधातन्नं महागुणं गावः सर्वगुणोपेता वासस्रगृक्ममालिनीः आत्मजाभ्युदयार्ताय प्राधाते चान्वयुञ्जत विप्रामन्त्रविदो युक्ताः तैर्याः प्रोक्तास्तथाशिषः तान् निष्फला भविष्यन्ति न कदाचिदभिस्फुटम् एकदारोहमारूढं लालयन्ती सुतं सती गरिमानं शिशोर्वोढुं न सेहे गिरिकूटवत् भूमौ निधाय तं गोपी विस्मिता भारपीडिता महापुरुषमादध्यो जगतामास कर्मसु दैत्यो नाम्ना तृणावर्तः कंसभृत्यः प्रणोदितः
चक्रवातस्वरूपेण जगारासीनमर्भकं गोकुलं सर्वमावृण्वन् मुष्णंश्चक्षुंशिरेणुभिः ईरयन् सुमहाघोर शब्देन प्रदिशो दिशः मुहूर्तमभवद्घोष्टं रजसा तमसावृतं सुतं यशोदा नापश्यत् तस्मिन् यस्तवति यतः नापश्यत् कश्चनात्मानं परं चापि विमोहितः तृणावर्तनिसृष्टाभिः शर्कराभिर्वुपद्रुतः इति करपवनचक्रपां सुवर्षे सुतपदवीमबलाविलक्ष्य माता अतिकरुणमनुस्मरन्त्यशोचद् भुवि पतितामृतवत्सकायता गौः रुदितमनुनिशम्य तत्र गोप्यो वृषमनुतप्तधियोऽश्रुपूर्णमुख्यः रुरुधुरानुपलभ्य नन्दसूनुं पवनवुपारतपां सुवर्षवेगे तृणावर्तशान्तरयो वात्यारूपधरोहरन् कृष्णं नभो गतो गन्तुं नाशक्नोद्भूरिभारभृते तमश्मानं मन्यमान आत्मनो गुरुमत्तया गले गृहीत उत्स्रष्टुं नाशक्नोदद्भुतार्भकं गलग्रगणनिश्चेष्टो दैत्यो निर्गतलोचनः अव्यक्तरावोऽन्यपतत् सगभालो व्यसुर्व्रजे तमन्तरिक्षात् पतितं शिलायां विशीर्ण सर्वावयवं कराळं पुरं यथा रुद्रशरेण विद्धं स्त्रियो रुधत्यो ददृशुः समेताः प्राधाय मात्रे प्रतिहृत्य विस्मिताः कृष्णं च तस्योरसि लम्भमानं तं स्वस्तिमन्तं पुरुषाधनीतं विहाय सा मृत्युमुखात् प्रमुक्तं गोप्यश्च गोपाः किल नन्दमुख्या लब्ध्वा पुनः प्रापुरतीव मोदम् अहो बताद्यद्भुतमीक्ष रक्षसा बालो निवृत्तिं गमितोऽभ्यगात् पुनः हिंस्रस्वपापेन विहिंसितः कलः साधु समत्वेन भयात् विमुच्यते किं नस्तपश्चीर्णमदोक्षजार्जनं पूर्तेष्टदत्तं उत भूतसौहृदं यत्सम्परेतः पुनरेव बालको दिष्ट्या स्वबन्धून् प्रणयन् उपस्थितः दृष्ट्वाद्भुतानि बहुशो नन्दगोपो बृहद्वने वसुदेववचो भूयो मानयामास विस्मितः एकदार्भकमाधाय स्वाङ्कमारोप्य भामिनी प्रस्नुतं पाययामास स्तनं स्नेहपरिप्लुता पीतप्रायस्य जननी सा तस्य रुचिरस्मितं मुखं लालयति राजन् जृम्भतो ददृशे इदं कं रोदसी ज्योतिरनीकमाशाः सूर्येन्दुवह्निश्वसनाम्बुदींश्च द्वीपान्नगांस्तद्दुहितॄर्वनानि भूतानि यानि स्थिरजङ्गमानि सावेक्ष्य विश्वं सहसा राजन् सञ्जातवेपतुः सम्मील्य मृगशावाक्षी नेत्रे आसीत् सुविस्मिता। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे तृणावर्तमोक्षो नाम सप्तमोऽध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ अष्टमोऽध्यायः।
श्रीशुक उवाच गर्गः पुरोहितो राजन् यदूनां सुमहातपाः व्रजं जघामनन्दस्य वसुदेव प्रचोदितः तं दृष्ट्वा परमप्रीतः प्रत्युत्थाय कृताञ्जलिः आनर्चादोक्षजधिया प्रणिपात पुरःसरं सूपविष्टं कृतातिथ्यं गिरासूनृतया मुनिं नन्दयित्वा ब्रवीद् ब्रह्मन् पूर्णस्य करवाम किं महद्विचलनं नॄणां गृहीणां दीनचेतसां निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् ज्योतिषामयनं साक्षात् यत्तज्ज्ञानमधीन्द्रियं प्रणीतं भवता येन पुमान् वेद परावरं त्वं हि ब्रह्मविदां श्रेष्ठः संस्कारान् कर्तुमर्हसि बालयोरणयोर्नॄणां जन्मना ब्राह्मणो गुरुः। गर्ग उवाच यदूनामहमाचार्यः ख्यातश्च भुवि सर्वतः सुतं मया संस्कृतं ते मन्यते देवकी सुतं कंसः पापमतिः सख्यं तव चानकदुन्दुभेः देवक्याष्टमो गर्भो न स्त्री भवितुमर्हति इति सञ्चिन्तयन् श्रुत्वा देवक्या धारिकावचः अपि हन्ताघता शङ्कः तर्हि तन्नो नयो भवेत्। नन्द उवाच अलक्षितोऽस्मिन् रहसि मामकैरपि गोव्रजे कुरु द्विजाति संस्कारं स्वस्ति वाचनपूर्वकम्। श्रीशुक उवाच एवं सम्प्रार्थितो विप्रः स्वचिकीर्षितं एव तत् चकार नामकरणं गूढो रहसि बालयोः। गर्ग उवाच अयं गिरोहिणी पुत्रः रमयन् सुहृदो गुणैः आख्यास्यते राम इति बलादिज्ञाद् बलं विदुः यदूनामपृथग्भावात् सङ्कर्षणं उशन्त्युत आसन् वर्णास्त्रयो हि यस्य गृह्णतोऽनुयुगं तनूः शुक्लो रक्तस्तथा भीतः इदानीं कृष्णतां गतः प्रागयं वसुदेवस्य क्वचित् जातस्तवात्मजः वासुदेव इति श्रीमान् अभिज्ञा सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्मानुरूपाणि तान्यगं वेदनो जनाः एष वः श्रेयाधास्यद् गोपगोकुलनन्दनः अनेन सर्वदुर्गानि यूयं मञ्जस्तरिष्यत पुराणेन व्रजपते साधवो दस्युपीडिताः अराजके रक्ष्यमाणा जिघ्योर्दस्यून् समेधिताः ययेतस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः नारयोऽभिभवन्त्येतान् विष्णुपक्षानि वासुराः तस्मान्नन्दात्मजोऽयं ते नारायणसमो गुणैः श्रिया कीर्त्यान्वुभावेन गोपायस्व समाहितः इत्यात्मानं समाधिष्य गर्गे च स्वगृहं गते नन्दप्रमुदितो मेन आत्मानं पूर्णमाशिषां कालेन व्रजताल्पेन गोकुले रामकेशवौ जानुभ्यां सह पाणिभ्यां रिङ्गमाणो विजहृतुः तावङ्घ्रियुग्ममनुकृष्य सरीसृपन्तौ घोषप्रघोषरुचिरं व्रजकर्तमेषु तन्नादहृष्टमनसौ अनुसृत्य लोकं मुग्धप्रभीतवधूपेयतुरन्ति मात्रोः
तन्मातरौ निजसुतौ गृणया स्नुवन्त्यौ पङ्काङ्घरागरुचिरौ उपगुह्यदोर्भ्यां दत्त्वा स्तनं प्रपिबतो स्म मुखं निरीक्ष्य मुग्धस्मिताल्पदशनं ययुतुः प्रमोदं यर्यङ्गनादर्शनीयकुमारलीलौ अन्तर्व्रजे तदभला प्रगृहीतपुच्छैः वत्सैर्यितस्तत उभौ अनुकृष्यमाणौ प्रेक्षन्त्य उज्जितगृहा जगृशोर्हसन्त्यग शृङ्ग्यग्निदं श्रियसि जलद्विजकण्टकेभ्यः क्रीडापरावति चलो स्वसुतौ निषेद्धुं गृह्यानि कर्तुमपि यत्र न तज्जनन्यौ शेकातापतुरलं मनसो नभस्तां कालेनाल्पेन राजर्षे रामः कृष्णश्च गोकुले अगृष्टजानुभिः पद्भिः विचक्रमतुरञ्जसां ततस्तु भगवान् कृष्णो वयस्यैर्व्रजबालकैः सह रामो व्रजस्त्रीणां चिक्रीडे जनयन्मुदं कृष्णस्य गोप्यो रुचिरं वीक्ष्य कौमारचापलं शृण्वत्याः किल तन्मातुः इति होचुः समागताः वत्सान्मुञ्चन् क्वचिद् समये क्रोशसञ्जातः सः स्तेयं स्वाध्वन्यतदतिपयः कल्पितैस्तेययोगैः मर्खान् बोक्ष्यन् विभजति स चेनातिभाण्डं भिनत्ति द्रव्यालाभे स गृहकुपितो यात्युपक्रोश्यतोकान् हस्ताग्राह्ये रचयति विधिं पीठकोलूकलाद्यैः चित्रं ह्यन्तर्निहितवयुनः शिक्यभाण्डेषु तद्वित् द्वान्तकारे धृतमणिघनं स्वाङ्गमर्तप्रदीपं काले गोप्यो यर्हि गृहकृत्येषु सुव्यग्रचित्ताः एवं दार्ष्ट्यान्युशति कुरुते मेघनाधीनिवास्तौ स्तेयोपायैर्विरचितकृतिः सुप्रतीको यतास्ते इत्थं स्त्रीभिः सभयनयन श्रीमुखालोकिनीभिः व्याख्यातार्ता प्रहसितमुखी न हि उपालब्धुमैच्छते एकदा क्रीडमानास्ते रामाध्या गोपधारकाः कृष्णो मृदं भक्षितवान् इति मात्रे न्यवेदयन् सा गृहीत्वा करे कृष्णम् उपालभ्य हितैषिणी यशोदा भयसम्भ्रान्त प्रेक्षणाक्षम् अभाषत कस्मान् मृदमधान्तात्मन् भवान् भक्षितवान् रगग वदन्ति तावकाह्येति कुमारास्ते अग्रजोऽप्ययम् श्रीकृष्ण उवाच नाहं भक्षितवानम्भ सर्वे मिथ्याभिशंसिनः यदि सत्यगिरस्तर्हि समक्षं पश्य मे मुखं यद्येवं तर्हि व्याधेहीति उक्तः स भगवान् हरिः व्याधत्ता व्याहतैश्वर्यः क्रीडामनुजबालकः सा तत्र ददृशे विश्वं जगत्स्तास्नुचघं दिशः साध्रिद्वीपाब्धिभूगोळं सवाय्वग्निं तु तारकं ज्योतिश्चक्रं जलं तेजो नभस्वान्वियदेव च वैकारिकानीन्द्रियाणि मनोमात्रा गुणास्त्रयः एतद्विचित्रं सहजीवकाल स्वभावकर्माशय लिङ्गभेदं सूनोस्तनो वीक्ष्य विधारितास्ये व्रजं सहात्मानमवापशङ्कां किं स्वप्न एतद्भुत देवमाया किं वा मदीयो बत बुद्धिमोहः अतो अमुष्यैव ममार्भकस्य
यः कश्चनोत्पत्तिकात्मयोगः अतो यतावन्न वितर्कगोचरं चेतो मनः कर्म वचोभिरञ्जसा यताश्रयं येन यतः प्रतीयते सुधुर्विभाव्यं प्रणतास्मि तत्पदम् अहं ममासौ पतिर्येष मे सुतो व्रजेश्वरस्याखिल वित्तपासति गोप्यश्च गोपासग गोधनाश्च मे यन्माययेत्तं कुमतिः स मे गतिः इत्थं विदित्त तत्त्वायां गोपिकायां स ईश्वरः वैष्णवीं व्यतनोन्मायां पुत्रस्नेहं मयिं विभुः सद्यो नष्टस्मृतिर्कोऽपि सारोभ्यारोगमात्मजं प्रवृद्धस्नेहकलिल हृदयासीद् यथा पुरा त्रय्या च उपनिषद्भिश्च साङ्ख्ययोगैश्च सात्वतैः उपगीयमानमाहात्म्यं हरिं सामन्यतात्मजम् राजोवाच नन्दः किमकरोद्ब्रह्मन् श्रेय एवं मगोधयं यशोदा च मगाभागा पपौ यस्यास्तनं हरिः पितरौ नान्वविन्धेतां कृष्णोद्धारार्भके हितं गायन्त्यद्यापि कवयो यल्लोकशमलापहं श्रीशुक उवाच द्रोणो वसूनां प्रवरो दरया सह भार्यया करिष्यमाणादेशान् ब्रह्मणस्तमुवाचः जातयोर्नौ महादेवे भुवि विश्वेश्वरे हरौ भक्ति स्यात् परमालोके ययाज्ञो दुर्गतिं तरेत् अस्त्वित्युक्तः स भगवान् व्रजे द्रोणो महायशाः जज्ञे नन्द इति ज्ञातो यशोदा सादराभवत् ततो भक्तिर्भगवती पुत्री भूते जनार्दने दम्पत्योर्नितरामासीत् गोपगोपीषु भारत कृष्णो ब्रह्मणाधीशं सत्यं कर्तुं व्रजे विभुः सह रामो वसंश्चक्रे तेषां प्रीतिं स्वलीलया। ॐ इति श्रीमद्भागवते महापुराणे पारमहंसे संहितायां दशमस्कन्धे पूर्वार्धे तृणावर्तमोक्षो नाम सप्तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।